माते व्यथा माच विमूढ़ दृष्ट्वा रूपं घोरमी दृंगमेद व्यपेत प्रीतमनास्व तदेव मे रूपमिदं प्रपश्य व्यथा मा च विमूढभावः माते व्यथा मा च विमूढभावः दृष्ट्वा रूपं घोरमीदृङ्ममेदं दृष्ट्वा रूपं घोरमिदृङ्ममेदं व्यपेतभिः प्रीतमनाः पुनस्त्वम् व्यपेतभिः प्रीतमनाः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य तदेव मे रूपमिदं प्रपश्य मा ते व्यथा मा च विमूढभावः दृष्ट्वा रूपं घोरमी दृङ्मेवदं व्यपेतभिः प्रीतमनाः पुनस्त्वम् तदेव मे रूपमिदं प्रपश्य